ஸ்ரீமத்பாகவத மகாபுராணம் இரண்டாவது ஸ்கந்தம் அத்தியாயம் 6. ஸ்ரீமத்பாகவத மகாபுராணம் செகண்ட் ஸ்கந்தா சாப்டர் 6. விராட் புருஷனின் மகிமை விளக்கம். பிரம்மோவாச்ச வாசாம் வஹ்னேர்முகம் க்ஷேத்ரம் சந்தசாம் சப்த தாத்தவः ஹவ்ய கவ்யாமிருதான்னாம் ஜிஹ்வா சர்வ ரசஸ்ய ச சர்வாசூனாம் ச வாயோश्च தன்னாசே பரமாயனே அஸ்வினோ ரோஷதீனாம் ச கிராணோ மோத பிரமோதயோः ரூபாணாம் தேஜசாம் சக்ஷுர்திவ சூர்யஸ்ய சாக்ஷிணி கர்ணௌ திசாம் ச தீர்த்தானாம் श्रोत्रमाकाशशब्दयोः तद्गात्रं वस्तु साराणां सौभगस्य च भाजनं त्वगस्य स्पर्शवायोश्च सर्वमेदस्य चैव हि रोमान्युद्भिज्जजातीनां यैर्वा यज्ञस्तु संवृतः केशश्मश्रुणकान्यस्य शिलालोहाभ्रविद्युतां बाहवो लोकपालानां प्रयासक्षेमकर्मणां विक्रमो भूर्भुवस्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेश्चरण आस्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसशिष्ण उपस्थस्तु प्रजाध्यानन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निवृत्तेर्मृत्यो निरयस्य घुतस्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिमः नाढ्यो नदीनां तु गोत्राणाम् अस्ति संहतिः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसः पदम् धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव त इमे मुनयोऽग्रजाः सुरासुरनरा नागा खगा मृगसरीसृपाः गन्धर्वाप्सरसो यक्षो रक्षो भूतगणोरगाः पश्वपितरसिद्धा विद्याद्राश्चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभौकसः ग्रहर्क्षकेतवस्तारास्तडितस्तनयित्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवश्च यत् तेनेदमावृतं विश्वं वितस्तिमधितिष्ठति स्वधिष्ण्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपं स्तपत्यन्तर्बहिः पुमान् सोऽमृतस्याभयस्येषो मर्त्यमन्नं यदत्यघात् महिमैष तथो ब्रह्मन् पुरुषस्य धुरत्ययः पादेषु सर्वभूतानि पुंसस्थितिपथो विदुः अमृतं क्षेममभयं त्रिमूर्ध्नोधायि मूर्धसु पादास्त्रयो बहिश्चासन्नप्रजानां य आश्रमाः अन्तस्त्रिलोक्यास्त्वपरो गृहमेधो बृहद्व्रतः श्रुतिविचक्रमे विश्वं शासनानः शने उभे यदविद्या च विद्या च पुरुषस्धूबयाश्रयः यस्मादण्डं विराज्जज्ञे
भूदेन्द्रियगुणात्मकः तद्द्रव्यमत्यघात् विश्वं गोभी सूर्य इवातपन् यदास्य नाभ्यान्नलिनादहमासं महात्मनः नाविदं यज्ञसंभारान् पुरुषा वयवाधृते तेषु यज्ञस्य पशवः सवनस्पतयः कुशाः इदं च देवयजनं कालश्चोरुगुणान्वितः वस्तून्योषधयः स्नेहा रसलोहमृदोज्जलं रुचो यजूंषि सामानि चातुर्होत्रं च सत्तमा नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमकल्प संकल्पस्तन्त्रमेव च गतयो मतयः श्रद्धा प्रायश्चित्तं समर्पणं पुरुषावयवैरेते संभारा संवृता मया इति संवृतसंभार पुरुषावयवैरहं तमेव पुरुषं यज्ञं तेनैवायजमीश्वरं ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजिरे ऋषयो परे पितरो विबुधा दैत्या मनुष्या क्रतुभिर्विभुं नारायणे भगवति तदिदं विश्वमाहितं गृहीतमायोरुगुण सर्गाधावगुणस्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिदृक् इति देभिहितं तात यतेधम् अनुपृच्छसि नान्यद्भगवतः किञ्चित् भाव्यं सदसदात्मकं न भारतीमेङ्गमृषोपलक्ष्यते न वै क्वचिन्मे मनसो मृषा गतिः न मे ऋषिकानि पतन्त्यसत्पथे यन्मे हृदौत्कण्ठ्यवता धृतो हरिः सोऽहं समां नायमयस्तपोमयः प्रजापतीनामभिवन्दितः पतिः आस्ताय योगं निपुणं समाहितः तं नाद्य गच्छं यत आत्मसम्भवः नतोऽस्म्यहं तच्चरणं समीयुषां भवच्छिदं स्वस्त्ययनं सुमङ्गलम् यो ह्यात्ममाया विभवं स्म पर्यगाद् यथा नभस्वान्तमथा परे कुतः नाहं न यूयं यधृतां गतिं विदुः न वामदेव किमुता परे सुराः तन्मायया मोहितबुद्ध्यसत्विधं विनिर्मितं चात्मसमं विचक्ष्महे यस्यावतारकर्माणि गायन्ति ह्यस्मदादयः नयं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्यपुरुषः कल्पे कल्पे सृजत् यजः आत्मात्मन्यात्मनात्मानं संयच्छति च पाति च विशुद्धं केवलं ज्ञानं प्रत्यक्सम्यगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयम् ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशयाः यदा तदेवासत्तर्कैस्तिरोधीयेत विप्लुतम्
आद्योऽवतारपुरुषः परस्य कालस्वभावसदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वराट् सास्नु चरिष्णु भूम्ना अहं भवो यज्ञ इमे प्रजेशा दक्षाधयो ये भवदादयश्च स्वर्लोकपाला खगलोकपाला नृलोकपालास्तललोकपालाः गन्धर्वविद्याधरचारणेशा ये यक्षरक्षोरगणाकनाथाः ये वा ऋषीणां वृषभापितॄणां दैत्येन्द्रसिद्धेश्वरदानवेन्द्राः अन्ये च ये प्रेतपिशाचभूत कूष्माण्डयाधो मृगपक्ष्यदीशाः यत्किं च लोके भगवन्महस्व दोजःसहस्वत्फलवत् क्षमावत् श्रीह्रीविभूत्यात्मवतद्भुतार्णं तत्त्वं परं रूपवदस्वरूपं प्राधान्यतो यानृष आमनन्ति लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्णकषायशोणान् अनुग्रहमिष्येत इमान् शुभेशान्. ஸ்ரீமத்பாகவத மகாபுராணம் 2வது ஸ்கந்தத்தில் 6வது அத்தியாயம் சம்பூர்ணம். கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா நாராயண அகில குரு பகவன் நமஸ்தே.